त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाकै बिल्वपत्रैश्च अच्छिद्रै कोमलै शुभै शिवपूजा करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणम् सालग्रामशिलामेकं विप्राणां जातु चार्पयात् सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि चकोटिकन्या महादानम् एकबिल्वं शिवार्पणम् लक्ष्मास्तनत उत्पन्नं महादेवस्य च प्रियम् लक्ष्मास्तनत उत्पन्नं महादेवस्य च प्रियम् बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृश्य एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मज्जतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्